शास्त्र सिद्धांत लेश संग्रहस्य प्रथम परिच्छेदे क्रियमाणम् इदं पंचमं भाषणम्। अत्र आदितः श्रवण विधि विचारान्तम् अप्पय्य दीक्षिताचार्य विरचित ग्रन्थस्य पाठः क्रियते। भवन्तः भूयशः ग्रन्थं श्रुत्वा स्मरन्तु इति धिया अयं पाठः अत्र योजितः। ओम श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। वेदान्तार्थविभासकाय गुरवे शान्ताय सन्न्यासिने नानावादिनगेन्द्रसङ्घपवये योगीन्द्रवन्द्याय च मोहध्वान्तदिवाकराय भगवत्पादाभिधां बिभ्रते तस्मै भाष्यकृते नमोऽस्तु सततं पूर्णाय बोधात्मने। ईश्वरो गुरुरात्मेति मूर्तिभेदविभेदिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोः श्रित्वा प्रणमामि मुहुर्मुहुः। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। शास्त्र सिद्धांत लेश संग्रहस्य मंगल श्लोकाः। अधिगतभिदा पूर्वाचार्यानुपेत्य सहस्रधा सरिदिव महीभेदान् सम्प्राप्य शौरिपदोद्गता जयति भगवत्पादश्रीमन्मुखाम्बुजनिर्गता जननहरणी सूक्तिर्ब्रह्माद्वयैकपरायणा प्राचीनैर्व्यवहारसिद्धविषयेष्वात्मैक्यसिद्धौ परम् सन्नह्यद्भिरनादरात् सरणयो नानाविधादर्शिताः तन्मूलानिह संग्रहेण कतिचित् सिद्धान्तभेदान् धियः शुद्ध्यै संकलयामि तात चरण व्याख्यावचः ख्यापितान् तेषु पपादनापेक्षान् पक्षान् प्रायो यथामति युक्त्योपपादयन्नेव लिखाम्यनतिविस्तरम्। श्रवण विधि विचारे विधित्रैविध्य विषये ग्रन्थः। अत्र कानिचन वाक्यानि त्यक्तानि। तत्र तावत् आत्मावारे द्रष्टव्य श्रोतव्यः इत्याधीत सांग स्वाध्यायस्य वेदान्तैरापात प्रतिपन्ने ब्रह्मात्मनि समुदित जिज्ञासस्य तज्ञानाय वेदांत श्रवणे विधि प्रतीयमानः किं विध इति चिन्त्यते। तिस्रः खलु विधेर्विधाः अपूर्व विधिः नियम विधिः परिसंख्या विधिश्चेति। तत्र कालत्रयेपि कथमपि अप्राप्तस्य प्राप्तिफलको विधिः आद्यः यथा व्रीहीन् प्रोक्षतीति। नात्र व्रीहीणां प्रोक्षणस्य संस्कारकर्मणः विना विनियोगं मानान्तरेण कथमपि प्राप्तिरस्ति। पक्षप्राप्तस्य अप्राप्तांश परिपूरणफलको विधिः द्वितीयः यथा व्रीहीन् अवहन्ति इति। अत्र विध्यभावेपि पुरोडाश प्रकृतिद्रव्याणां व्रीहीणां तण्डुलनिष्पत्त्याक्षेपादेव अवहनन प्राप्तिः भविष्यतीति न तत्प्राप्त्यर्थोऽयं विधिः। किन्तु आक्षेपाद् अवहनन प्राप्तौ तद्वदेव
लोकावगत कारणत्वा विशेषात् नख विदलनादिरपि पक्षे प्राप्नुयादिति अवहनन अप्राप्तांश सद्भावात् तदंश परिपूर्ण फलकः। द्वयोः शेषिणोः एकस्य शेषस्य वा एकस्मिन् शेषिणि द्वयोः शेषयोर्वा नित्यप्राप्तौ शेष्यन्तरस्य शेषान्तरस्य वा निवृत्तिफलको विधिः तृतीयः। यथा अग्निचयने इमाम अगृह्णन् रशनां ऋतस्येत्यश्वाभिधानीम् आदत्ते इति। यथा वा चातुर्मास्यान्तर्गतेष्टि विशेषे गृहमेधीये आज्यभागौ यजतीति। अग्निचयने अश्वरशनाग्रहणं गर्दभरशनाग्रहणं चेति द्वयम् अनुष्ठेयम्। तत्र अश्वरशनाग्रहणे इमाम अगृह्णन् इति मंत्रो लिंगादेव रशनाग्रहण प्रकाशन सामर्थ्य रूपात् नित्यं प्राप्नोतीति न तत् प्राप्त्यर्थः तद अप्राप्तांश परिपूरणार्थो वा विधिः। किन्तु लिंगा विशेषात् गर्दभरशनाग्रहणेपि मंत्रः प्राप्नुयात् इति तन्निवृत्त्यर्थः। तथा गृहमेधीयस्य दर्शपूर्णमास प्रकृतिकत्वात् अतिदेशादेव आज्यभागौ नित्यं प्राप्नुतः इति न तत्र विधिः तत्प्राप्त्यांशः तत्प्राप्त्यर्थः तन्नियमार्थो वा। किन्तु अतिदेशात् प्रयाजादिकमपि प्राप्नुयाद् इति तन्निवृत्त्यर्थः। न च नियमविधावपि पक्षप्राप्ता अवहननस्य अप्राप्तांश परिपूरणे कृते तद अवरुद्धत्वात् पाक्षिक साधनान्तरस्य नख विदलनादेः निवृत्तिरपि लभ्यत इति इतर निवृत्ति फलकत्वा विशेषात् नियम परिसंख्ययोः फलतो विवेको न युक्त इति शंक्यम्। विधितः अवहनन नियमं विना आक्षेप लभ्यस्य नख विदलनादेः निवर्तयितुम् अशक्यतया अप्राप्तांश परिपूर्ण रूपस्य नियमस्य प्राथम्यात् विधेय अवहनन गतत्वेन प्रत्यासन्नत्वाच्च तस्यैव नियम विधि फलत्वोपगमात् तद अनुनिष्पादिन्या अविधेय गतत्वेन विप्रकृष्टायाः इतर निवृत्तेः सन्निकृष्ट फल संभवे फलत्वानौचित्यात्। अपूर्व विधि पक्ष विषये ग्रंथः। प्रकटार्थकाराचार्यस्य मतम्। प्रकटार्थकारादयः केचित् आहुः अपूर्व विधिरयम् प्राप्तत्वात् न हि वेदांत श्रवणं ब्रह्म साक्षात्कार हेतुः इत्यन्वय व्यतिरेक प्रमाणमस्ति। लोके कृतश्रवणस्यापि बहुशः तदनुत्पत्तेः अकृतश्रवणस्यापि गर्भगतस्य वामदेवस्य तदुत्पत्तेः उभयतो व्यभिचारात्। तस्माद् अपूर्व विधिरेव अयम्। भाष्येऽपि सहकार्यन्तर विधि पक्षेण तृतीयं तद्वतो विद्यादिवत् इत्यधिकरणे विद्या सहकारिणो मौनस्य बाल्य पाण्डित्यवत् विधिरेव आश्रयितव्यः अपूर्वत्वात् इति पाण्डित्य शब्दशब्दिते श्रवणे अपूर्व विधिरेव अंगीकृतः इति। अथ नियम विधि पक्ष विषये ग्रंथः। विवरणमतम्। वेदांत श्रवणस्य नित्यापरोक्ष ब्रह्म साक्षात्कार हेतुत्वं न अप्राप्तम् अपरोक्ष वस्तु विषयक प्रमाणत्वावच्छेदेन साक्षात्कार हेतुत्वस्य प्राप्तेः शाब्दापरोक्षवादे व्यवस्थापनात् तदर्थमेव हि तत्प्रस्तावः। न च उक्तः उभयतो व्यभिचारः सहकारी वैकल्येन अन्वय व्यभिचारस्य अदोषत्वात् जातिस्मरस्य जन्मांतर श्रवणात् फल संभवेन व्यतिरेक व्यभिचाराभावात्। अन्यथा व्यभिचारेणैव हेतुत्व बाधे श्रुत्यापि तत्साधनता ज्ञाना असंभवात्। घट साक्षात्कारे चक्षुरतिरेकेण त्वगिन्द्रियमिव ब्रह्म साक्षात्कारे श्रवणातिरेकेण उपायांतरमस्तीति शंकायां
व्यतिरेक व्यभिचारस्यापि अदोषत्वात् तथा च प्राप्तत्वात् न अपूर्व विधि। अतएव आवृत्तिरसकृद उपदेशात् इत्यधिकरण भाष्ये दर्शन पर्यवसानानि हि श्रवणादीनि आवर्त्यमानानि दृष्टार्थानि भवन्ति यथा अवघातादीनि तण्डुल निष्पत्ति पर्यवसानानि इति श्रवणस्य ब्रह्मदर्शनार्थस्य दृष्टार्थतया दार्शपूर्णमासिकावघातन्याय प्राप्तौ आवृत्त्युपदेशः अपूर्वविधित्वे तु स न संगच्छते सर्वौषधावघातवत्। अग्निचयने सर्वौषधस्य पूरयित्वा अवहन्ति अथैतद् उपदधाति इति उपधेयो लूखल संस्कारार्थत्वेन विहितस्य अवघातस्य दृष्टार्थत्वाभावात् न आवृत्तिरिति हि तंत्रलक्षणे स्थिता। अतः नियम विधिरेव अयम्। तदभावे हि यथा वस्तु किंचित् चक्षुषा वीक्षमाणः तत्र स्वागृहीते सूक्ष्मे विशेषान्तरे केनचित् कथिते तदवगमाय तस्यैव चक्षुषः पुनरपि सप्रणिधानं व्यापारे प्रवर्तते। एवं मनसा अहम् इति गृह्यमाणे जीवे वेदान्तैः अध्ययन गृहीतैः उपदिष्टं निर्विशेष ब्रह्म चैतन्य रूपत्वम् आकर्ण्य तदवगमाय तत्र सावधानं मनस एव प्रणिधाने कदाचित् पुरुषः प्रवर्तेत इति। वेदांत श्रवणे प्रवृत्तिः पाक्षिकी स्यात्। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति श्रुतिः मनसैवानुद्रष्टव्यं दृश्यते त्वग्र्यया बुद्ध्या इत्यपि श्रवणेन अनवहित मनोविषया इति शंका संभवात्। अथवा जुष्टं यदा पश्यत्यन्यमीशम् अस्य महिमानमिति वीतशोकः इत्यादि श्रवणात् भिन्नात्मज्ञानात् मुक्तिरिति भ्रम संभवेन मुक्ति साधन ज्ञानाय भिन्नात्म विचार रूपे शास्त्रांतर श्रवणेपि पक्षे प्रवृत्ति स्यादिति अद्वैतात्म पर वेदांत श्रवण नियम विधिः अयमस्तु। स्वप्रयत्न मात्र पूर्वकस्यापि वेदांत विचारस्य सत्ता निश्चय रूप ब्रह्म साक्षात्कारार्थत्वेन पक्षे प्राप्तौ गुरुमुखाधीन श्रवण नियम विधिः अस्तु। अथवा अद्वैतात्म परभाषा प्रबंध श्रवणस्य पक्षे प्राप्त्या वेदांत श्रवणे नियम विधिरस्तु। न च नम्लेच्छित वै नापभाषित वै इत्यादि निषेधादेव तदप्राप्तिः। शास्त्र व्युत्पत्ति मान्द्यात् वेदांत श्रवणम् अशक्यमिति पुरुषार्थ निषेधम् उल्लङ्घ्यापि भाषा प्रबंधेन अद्वैतं जिज्ञासमानस्य तत्र प्रवृत्ति संभवेन नियम विधेः अर्थवत्वोपपत्तेः। यद्वा यथा मंत्रैरेव मंत्रार्थ स्मृति साध्या इति नियमः तन्मूलक कल्पसूत्रात्मीय ग्रहणक वाक्यादीनाम् अपि पक्षे प्राप्तेः तथा वेदांत मूलकेतिहास पुराण पौरुषेय प्रबंधानाम् अपि पक्षे प्राप्ति संभवात् नियमोऽयम् अस्तु। अथ विवरणैकदेशी मतम्। कृतश्रवणस्य प्रथमं शब्दात् निर्विचिकित्सं परोक्षज्ञानमेव उपपद्यते। शब्दस्य परोक्षज्ञान जनन स्वाभाव्येन क्लिप्त सामर्थ्य अनतिलंघनात् पश्चात् कृत मनन निदिध्यासनस्य सहकारी विशेष संपन्नात् तत एव अपरोक्षज्ञानं जायते। ततश्च शब्दस्य स्वतः स्वविषये परोक्षज्ञान जनकत्वस्य भावना प्रचय सहकृत ज्ञान करणत्व अवच्छेदेन अपरोक्षज्ञान जनकत्वस्य प्राप्तत्वात् पूर्ववत् नियम विधिरिति तदेकदेशिनः। अथ श्रवणं केवलं परोक्षज्ञानार्थकम् इति वादिनां मतम्। वेदांत श्रवणेन न ब्रह्म साक्षात्कारः किन्तु
मनसैव मनसैवानुद्रष्टव्यम् इति श्रुतेः। शास्त्राचार्योपदेश शमदमादि संस्कृतं मन आत्मदर्शने करणम् इति गीता भाष्य वचनाच्च श्रवणं तु निर्विचिकित्स परोक्षज्ञानार्थमिति तादर्थ्येनैव नियमविधिः इति केचित्। अथ मनस्सहकारितया श्रवणम् अपरोक्षज्ञानार्थकम् इति वादिनां मतम्। अपरोक्षज्ञानार्थत्वेनैव श्रवणे नियमविधिः द्रष्टव्य इति फलकीर्तनात् तादर्थ्यञ्च तस्य करणभूत मनस्सहकारितयैव न साक्षात् शाब्दापरोक्षज्ञानानङ्गीकरणात् न च तस्य तेन रूपेण तादर्थ्यं न प्राप्तमिति अपूर्वविधित्वप्रसङ्गः। श्रावणेषु षड्जादिषु समारोपित परस्पर अविवेक निवृत्त्यर्थ गांधर्व शास्त्र श्रवण सहकृत श्रोत्रेण परस्पर असंकीर्ण तद याथार्थ्य अपरोक्ष दर्शनेन प्रकाशमाने वस्तुनि आरोपित अविवेक निवृत्त्यर्थ शास्त्र सद्भावे तच्छ्रवणं तत्साक्षात्कार जनकेन्द्रिय सहकारी भावेन उपयुज्यत इति अस्य क्लिप्तत्वात् इति अपरे। अत्र षड्जादि विषये यदुक्तं तत् पूर्वस्मिन् भाषणे न व्याख्यातम्। अर्थावगमने असौकर्यमस्ति चेत् पृच्छन्तु। अथ संक्षेप शारीरकानुसारिणां मतम्। वेदांत वाक्यानाम् अद्वितीये ब्रह्मणि तात्पर्य निर्णयानुकूल न्याय विचारात्मक चेतोवृत्ति विशेष रूपस्य श्रवणस्य न ब्रह्मणि परोक्षम अपरोक्षम वा ज्ञानं फलं तस्य शब्दादि प्रमाण फलत्वात् न च उक्त रूप विचारावधारित तात्पर्य विशिष्ट शब्दज्ञानमेव श्रवणमस्तु तस्य ब्रह्मज्ञानं फलं युज्यते इति वाच्यं ज्ञाने विध्य अनुपपत्तेः। श्रवण विधेः विचार कर्तव्यता विधायक जिज्ञासा सूत्र मूलत्वोपगमाच्च ऊहापोहात्मक मानस क्रियारूप विचारस्यैव श्रवणत्वौचित्यात् तस्मात् तात्पर्य निर्णय द्वारा पुरुषापराध निरासार्थत्वेनैव विचार रूपे श्रवणे नियमविधिः द्रष्टव्यः इति तु दर्शनार्हत्वेन स्तुतिमात्रं न श्रवण फल संकीर्तनम् इति संक्षेप शारीरकानुसारिणः। अथ परिसंख्या विधि पक्ष विषये ग्रन्थः। वार्तिकानुसारिणां केषाञ्चित् आचार्याणां मतम्। ब्रह्मज्ञानार्थं वेदांत श्रवणे प्रवृत्तस्य चिकित्साज्ञानार्थं चरक सुश्रुतादि श्रवणे प्रवृत्तस्येव मध्ये व्यापारान्तरेऽपि प्रवृत्तिः प्रसज्येत इति तन्निवृत्तिफलकः श्रोतव्य इति परिसंख्या विधिः। तमेवैकं जानथ आत्मानम् अन्या वाचो विमुञ्चथ इत्याथर्वणे कंठत एव व्यापारान्तर प्रतिषेधाच्च आसुप्तेरामृतेः कालं नयेद् वेदांत चिन्तया क्वचिन्नावसरं दत्वा कामादीनां मनागपि इत्यादि स्मृतेश्च नियमः परिसंख्या वा विध्यर्थोऽत्र भवेद् यतः अनात्मा दर्शनेनैव परात्मानमुपास्महे इति वार्तिकवचनानुसारिणः केचित् आहुः। अत्र वार्तिकम् इत्यत्र तकारद्वयं स्यात्। विध्यभाव पक्ष विषये अथ ग्रन्थः। आचार्य वाचस्पति मिश्रीयं मतम्। आत्मा श्रोतव्यः इति मननादिवत् आत्मविषयकत्वेन निबध्यमानं श्रवणम् आगमाचार्योपदेशजन्यम् आत्मविषयं ज्ञानमेव न तात्पर्य विचार रूपम् इति न तत्र कोऽपि विधिः। अतएव समन्वय सूत्रे
आत्मज्ञान विधि निराकरणानन्तरं भाष्यं किमर्थानि तर्हि आत्मा वा अरे द्रष्टव्यः इत्यादीनि वचनानि विधिच्छायानि स्वाभाविक प्रवृत्ति विषय विमुखीकरणार्थानीति ब्रूमः इत्यादि। यदि च वेदांत तात्पर्य विचारः श्रवणं तदा तस्य तात्पर्य निर्णय द्वारा वेदांत तात्पर्य भ्रम संशय रूप प्रतिबंधक निरास एव फलम न प्रतिबंधकांतर निरासो ब्रह्मावगमो वा तत्फलकत्वं च तस्य लोकत एव प्राप्तं साधनांतरं च किंचिद विकल्प्य समुच्चित्य वा न प्राप्तम् इति न तत्र विधित्रयस्यापि अवकाशः। विचार विद्य भावेपि विज्ञानार्थतया विधीयमानं गुरूपसदनं दृष्टद्वार संभवे अदृष्ट कल्पना अयोगात् गुरुमुखाधीन वेदांत विचार द्वारैव विज्ञानार्थं पर्यवस्यतीति। अतएव स्वप्रयत्न साध्य विचार व्यावृत्तिः अध्ययन विद्य भावे तु उपगमनं विधीयमानम् अक्षरावाप्त्यर्थत्वेन अविधीयमानत्वात् न तदर्थं गुरुमुखोच्चारणानुच्चारणमध्ययनं द्वारीकरोतीति लिखित पाठादि व्यावृत्त्यसिद्धेः सफलः अध्ययन नियम विधिः। एवंच श्रवण विद्यभावात् कर्मकांड विचारवत् ब्रह्मकांड विचारोपि अध्ययन विधि मूलः इति आचार्य वाचस्पति पक्षानुसारिणः। एवं श्रवण विधि विचार विषयकः ग्रंथः समाप्तः।